ನಮಸ್ಕಾರ, ಶುಭೋದಯ ನನ್ನೆಲ್ಲ ಆಧ್ಯಾತ್ಮ ಬಂಧುಗಳಿಗೆ ಶುಭ ಸೋಮವಾರ. ಇವತ್ತು ವಿಶೇಷವಾಗಿ ದ್ವಾದಶಿ ಸ್ನೇಹಿತರೆ. ನಿನ್ನೆ ಮೋಹಿನಿ ಏಕಾದಶಿಯನ್ನು ನಾವು ಆಚರಣೆಯನ್ನು ಮಾಡಿದ್ದೀವಿ. ಇವತ್ತು ದ್ವಾದಶಿಯನ್ನು ನಾವು ಆಚರಣೆ ಮಾಡ್ತಾ ಇದ್ದೇವೆ. ಮೋಹಿನಿ ಏಕಾದಶಿ ಅಥವಾ ಯಾವುದೇ ಏಕಾದಶಿ ಆಗಿರಲಿ, ಪೂರ್ಣ ಫಲ ನಿಮಗೆ ಪ್ರಾಪ್ತವಾಗಬೇಕು ಅಂತ ಹೇಳೋದಾದರೆ ದ್ವಾದಶಿಯ ದಿನ ವಿಶೇಷವಾಗಿ ಭಗವಂತನ ಅನುಗ್ರಹ ನಿಮಗೆ ಬೇಕು. ಹಾಗಾಗಿ ಈ ದಿನ ನಾನು ವೆಂಕಟೇಶ್ವರ ದೇವರ ಒಂದು ದ್ವಾದಶ ನಾಮ ಸ್ತೋತ್ರವನ್ನು ನಿಮಗೆ ಪಾರಾಯಣವನ್ನು ಮಾಡಿ ಕೇಳಿಸ್ತಾ ಇದ್ದೀನಿ. ಶ್ರೀನಿವಾಸರು ವಿಶೇಷವಾಗಿ ವಿಷ್ಣುವಿನ ಒಂದು ಅವತಾರವೇ ಅಲ್ವೇ? ಹಾಗಾಗಿ ಶ್ರೀನಿವಾಸರ ಒಂದು ದ್ವಾದಶ ನಾಮವನ್ನು ನಾನಿವತ್ತು ನಿಮಗೆ ಕೇಳಿಸ್ತಾ ಇದ್ದೀನಿ. ಬನ್ನಿ, ಭಕ್ತಿಯಿಂದ ಈ ಒಂದು ಶ್ಲೋಕವನ್ನು ಕೇಳಿಸ್ಕೊಳ್ಳೋಣ. ನಾವು ನಮ್ಮ ದಾರಿದ್ರ ದುಃಖ ಎಲ್ಲವನ್ನ ಕೂಡ ನಾಶ ಮಾಡಿಕೊಂಡು ಧನ ಧಾನ್ಯ ಸಮೃದ್ಧಿಯನ್ನು ಪಡೆಯೋಣ. ನಮ್ಮ ಸರ್ವ ಕಾಮಾರ್ಥಗಳು ಕೂಡ ಸಿದ್ಧಿಯನ್ನು ಮಾಡಿಕೊಡುವಂಥ ಒಂದು ಸ್ತೋತ್ರ, ವಿಶೇಷವಾದಂಥ ಒಂದು ಶ್ರೀನಿವಾಸರ ಸ್ತೋತ್ರ. ಬನ್ನಿ, ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ತಾವು ಕೂಡ ನನ್ನ ಜೊತೆ ಪಾರಾಯಣವನ್ನು ಕೇಳಿಸ್ಕೊಳ್ಳಿ. ನಾರಾಯಣೋ ಜಗನ್ನಾಥೋ ವಾರಿಜಾಸನವಂದಿತಃ ಸ್ವಾಮಿ ಪುಷ್ಕರಿಣೀವಾಸಿ ಶಂಖಚಕ್ರಗದಾಧರಃ ಪೀತಾಂಬರಧರೋ ದೇವೋ ಗರುಡಾಸನಶೋಭಿತಃ ಕಂದರ್ಪಕೋಟಿಲಾವಣ್ಯ ಕಮಲಾಯತಲೋಚನಃ ಇಂದಿರಾಪತಿ ಗೋವಿಂದಃ ಚಂದ್ರಸೂರ್ಯಪ್ರಭಾಕರಃ ವಿಶ್ವಾತ್ಮಾ ವಿಶ್ವಲೋಕೇಶೋ ಜಯ ಶ್ರೀ ವೆಂಕಟೇಶ್ವರಃ. ಏತದ್ವಾದಶನಾಮಾನಿ ತ್ರಿಸಂಧ್ಯಂ ಯಃ ಪಠೇನ್ನರಃ ದಾರಿದ್ರ್ಯದುಃಖನಿರ್ಮುಕ್ತೋ ಧನಧಾನ್ಯಸಮೃದ್ಧಿಮಾನ್ ಜನವಶ್ಯಂ ರಾಜವಶ್ಯ ಸರ್ವಕಾಮಾರ್ಥಸಿದ್ಧಿದಂ ದಿವ್ಯತೇಜಃ ಸಮಾಪ್ನೋತಿ ದೀರ್ಘಮಾಯುಶ್ಚ ವಿಂದತಿ ಗ್ರಹರೋಗಾದಿನಾಶಂ ಚ ಕಾಮಿತಾರ್ಥಫಲಪ್ರದಂ ಇಹ ಜನ್ಮನಿ ಸೌಖ್ಯಂ ಚ ವಿಷ್ಣು ಸಾಯುಜ್ಯಮಾಪ್ನುಯಾತ್. ನಾರಾಯಣೋ ಜಗನ್ನಾಥೋ ವಾರಿಜಾಸನವಂದಿತಃ ಸ್ವಾಮಿ ಪುಷ್ಕರಿಣೀವಾಸಿ ಶಂಖಚಕ್ರಗದಾಧರಃ ಪೀತಾಂಬರಧರೋ ದೇವೋ ಗರುಡಾಸನಶೋಭಿತಃ ಕಂದರ್ಪಕೋಟಿಲಾವಣ್ಯ ಕಮಲಾಯತಲೋಚನಃ ಇಂದಿರಾಪತಿ ಗೋವಿಂದಃ ಚಂದ್ರಸೂರ್ಯಪ್ರಭಾಕರಃ ವಿಶ್ವಾತ್ಮಾ ವಿಶ್ವಲೋಕೇಶೋ ಜಯ ಶ್ರೀ ವೆಂಕಟೇಶ್ವರಃ. ಏತದ್ವಾದಶನಾಮಾನಿ ತ್ರಿಸಂಧ್ಯಂ ಯಃ ಪಠೇನ್ನರಃ ದಾರಿದ್ರ್ಯದುಃಖನಿರ್ಮುಕ್ತೋ ಧನಧಾನ್ಯಸಮೃದ್ಧಿಮಾನ್ ಜನವಶ್ಯಂ ರಾಜವಶ್ಯ ಸರ್ವಕಾಮಾರ್ಥಸಿದ್ಧಿದಂ ದಿವ್ಯತೇಜಃ ಸಮಾಪ್ನೋತಿ ದೀರ್ಘಮಾಯುಶ್ಚ ವಿಂದತಿ ಗ್ರಹರೋಗಾದಿನಾಶಂ ಚ ಕಾಮಿತಾರ್ಥಫಲಪ್ರದಂ ಇಹ ಜನ್ಮನಿ ಸೌಖ್ಯಂ ಚ ವಿಷ್ಣು ಸಾಯುಜ್ಯಮಾಪ್ನುಯಾತ್. ನಾರಾಯಣೋ ಜಗನ್ನಾಥೋ ವಾರಿಜಾಸನವಂದಿತಃ ಸ್ವಾಮಿ ಪುಷ್ಕರಿಣೀವಾಸಿ ಶಂಖಚಕ್ರಗದಾಧರಃ ಪೀತಾಂಬರಧರೋ ದೇವೋ ಗರುಡಾಸನಶೋಭಿತಃ ಕಂದರ್ಪಕೋಟಿಲಾವಣ್ಯ ಕಮಲಾಯತಲೋಚನಃ ಇಂದಿರಾಪತಿ ಗೋವಿಂದಃ ಚಂದ್ರಸೂರ್ಯಪ್ರಭಾಕರಃ ವಿಶ್ವಾತ್ಮಾ ವಿಶ್ವಲೋಕೇಶೋ ಜಯ ಶ್ರೀ ವೆಂಕಟೇಶ್ವರಃ. ಏತದ್ವಾದಶನಾಮಾನಿ ತ್ರಿಸಂಧ್ಯಂ ಯಃ ಪಠೇನ್ನರಃ ದಾರಿದ್ರ್ಯದುಃಖನಿರ್ಮುಕ್ತೋ ಧನಧಾನ್ಯಸಮೃದ್ಧಿಮಾನ್ ಜನವಶ್ಯಂ ರಾಜವಶ್ಯ ಸರ್ವಕಾಮಾರ್ಥಸಿದ್ಧಿದಂ ದಿವ್ಯತೇಜಃ ಸಮಾಪ್ನೋತಿ ದೀರ್ಘಮಾಯುಶ್ಚ ವಿಂದತಿ ಗ್ರಹರೋಗಾದಿನಾಶಂ ಚ ಕಾಮಿತಾರ್ಥಫಲಪ್ರದಂ ಇಹ ಜನ್ಮನಿ ಸೌಖ್ಯಂ ಚ ವಿಷ್ಣು ಸಾಯುಜ್ಯಮಾಪ್ನುಯಾತ್. ನಾರಾಯಣೋ ಜಗನ್ನಾಥೋ ವಾರಿಜಾಸನವಂದಿತಃ ಸ್ವಾಮಿ ಪುಷ್ಕರಿಣೀವಾಸಿ ಶಂಖಚಕ್ರಗದಾಧರಃ ಪೀತಾಂಬರಧರೋ ದೇವೋ ಗರುಡಾಸನಶೋಭಿತಃ ಕಂದರ್ಪಕೋಟಿಲಾವಣ್ಯ ಕಮಲಾಯತಲೋಚನಃ ಇಂದಿರಾಪತಿ ಗೋವಿಂದಃ ಚಂದ್ರಸೂರ್ಯಪ್ರಭಾಕರಃ ವಿಶ್ವಾತ್ಮಾ ವಿಶ್ವಲೋಕೇಶೋ ಜಯ ಶ್ರೀ ವೆಂಕಟೇಶ್ವರಃ. ಏತದ್ವಾದಶನಾಮಾನಿ ತ್ರಿಸಂಧ್ಯಂ ಯಃ ಪಠೇನ್ನರಃ ದಾರಿದ್ರ್ಯದುಃಖನಿರ್ಮುಕ್ತೋ ಧನಧಾನ್ಯಸಮೃದ್ಧಿಮಾನ್ ಜನವಶ್ಯಂ ರಾಜವಶ್ಯ ಸರ್ವಕಾಮಾರ್ಥಸಿದ್ಧಿದಂ ದಿವ್ಯತೇಜಃ ಸಮಾಪ್ನೋತಿ ದೀರ್ಘಮಾಯುಶ್ಚ ವಿಂದತಿ. ग्रहरोगादिनाशं च कामितार्थफलप्रदम्। इह जन्मनि सौख्यं च विष्णुसायुज्यमाप्नुयात्। नारायणो जगन्नाथो वारिजासनवन्दितः स्वामी पुष्करिणीवासी शङ्खचक्रगदाधरः पीताम्बरधरो देवो गरुडासनशोभितः कन्दर्पकोटिलावण्यकमलायतलोचनः इन्दिरापतिगोविन्दश्चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जय श्रीवेङ्कटेश्वरः। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः दारिद्र्यदुःखनिर्मुक्तो धनधान्यसमृद्धिमान् जनवश्यं राजवश्य सर्वकामार्थसिद्धिदं दिव्यतेजः समाप्नोति दीर्घमायुश्च विन्दति। ग्रहरोगादिनाशं च कामितार्थफलप्रदम्। इह जन्मनि सौख्यं च विष्णुसायुज्यमाप्नुयात्। नारायणो जगन्नाथो वारिजासनवन्दितः स्वामी पुष्करिणीवासी शङ्खचक्रगदाधरः पीताम्बरधरो देवो गरुडासनशोभितः कन्दर्पकोटिलावण्यकमलायतलोचनः इन्दिरापतिगोविन्दश्चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जय श्रीवेङ्कटेश्वरः। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः दारिद्र्यदुःखनिर्मुक्तो धनधान्यसमृद्धिमान् जनवश्यं राजवश्य सर्वकामार्थसिद्धिदं दिव्यतेजः समाप्नोति दीर्घमायुश्च विन्दति। ग्रहरोगादिनाशं च कामितार्थफलप्रदम्। इह जन्मनि सौख्यं च विष्णुसायुज्यमाप्नुयात्। नारायणो जगन्नाथो वारिजासनवन्दितः स्वामी पुष्करिणीवासी शङ्खचक्रगदाधरः पीताम्बरधरो देवो गरुडासनशोभितः कन्दर्पकोटिलावण्यकमलायतलोचनः इन्दिरापतिगोविन्दश्चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जय श्रीवेङ्कटेश्वरः। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः दारिद्र्यदुःखनिर्मुक्तो धनधान्यसमृद्धिमान् जनवश्यं राजवश्य सर्वकामार्थसिद्धिदं दिव्यतेजः समाप्नोति दीर्घमायुश्च विन्दति। ग्रहरोगादिनाशं च कामितार्थफलप्रदम्। इह जन्मनि सौख्यं च विष्णुसायुज्यमाप्नुयात्। नारायणो जगन्नाथो वारिजासनवन्दितः स्वामी पुष्करिणीवासी शङ्खचक्रगदाधरः पीताम्बरधरो देवो गरुडासनशोभितः कन्दर्पकोटिलावण्यकमलायतलोचनः इन्दिरापतिगोविन्दश्चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जय श्रीवेङ्कटेश्वरः। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः दारिद्र्यदुःखनिर्मुक्तो धनधान्यसमृद्धिमान् जनवश्यं राजवश्य सर्वकामार्थसिद्धिदं दिव्यतेजः समाप्नोति दीर्घमायुश्च विन्दति। ग्रहरोगादिनाशं च कामितार्थफलप्रदम्। इह जन्मनि सौख्यं च विष्णुसायुज्यमाप्नुयात्। नारायणो जगन्नाथो वारिजासनवन्दितः स्वामी पुष्करिणीवासी शङ्खचक्रगदाधरः पीताम्बरधरो देवो गरुडासनशोभितः कन्दर्पकोटिलावण्यकमलायतलोचनः इन्दिरापतिगोविन्दश्चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जय श्रीवेङ्कटेश्वरः। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः दारिद्र्यदुःखनिर्मुक्तो धनधान्यसमृद्धिमान्। जनवश्यं राजवश्य सर्वकामार्थसिद्धिदं दिव्यतेजः समाप्नोति दीर्घमायुश्च विन्दति ग्रहरोगादिनाशं च कामितार्थफलप्रदम् इह जन्मनि सौख्यं च विष्णुसायुज्यमाप्नुयात्। नारायणो जगन्नाथो वारिजासनवन्दितः स्वामी पुष्करिणीवासी शङ्खचक्रगदाधरः पीताम्बरधरो देवो गरुडासनशोभितः कन्दर्पकोटिलावण्यकमलायतलोचनः इन्दिरापतिगोविन्दश्चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जय श्रीवेङ्कटेश्वरः। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः दारिद्र्यदुःखनिर्मुक्तो धनधान्यसमृद्धिमान् जनवश्यं राजवश्य सर्वकामार्थसिद्धिदं दिव्यतेजः समाप्नोति दीर्घमायुश्च विन्दति ग्रहरोगादिनाशं च कामितार्थफलप्रदम् इह जन्मनि सौख्यं च विष्णुसायुज्यमाप्नुयात्। नारायणो जगन्नाथो वारिजासनवन्दितः स्वामी पुष्करिणीवासी शङ्खचक्रगदाधरः पीताम्बरधरो देवो गरुडासनशोभितः कन्दर्पकोटिलावण्यकमलायतलोचनः इन्दिरापतिगोविन्दश्चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जय श्रीवेङ्कटेश्वरः। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः दारिद्र्यदुःखनिर्मुक्तो धनधान्यसमृद्धिमान् जनवश्यं राजवश्य सर्वकामार्थसिद्धिदं दिव्यतेजः समाप्नोति दीर्घमायुश्च विन्दति ग्रहरोगादिनाशं च कामितार्थफलप्रदम् इह जन्मनि सौख्यं च विष्णुसायुज्यमाप्नुयात्। नारायणो जगन्नाथो वारिजासनवन्दितः स्वामी पुष्करिणीवासी शङ्खचक्रगदाधरः पीताम्बरधरो देवो गरुडासनशोभितः कन्दर्पकोटिलावण्यकमलायतलोचनः इन्दिरापतिगोविन्दश्चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जय श्रीवेङ्कटेश्वरः। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः दारिद्र्यदुःखनिर्मुक्तो धनधान्यसमृद्धिमान् जनवश्यं राजवश्य सर्वकामार्थसिद्धिदं दिव्यतेजः समाप्नोति दीर्घमायुश्च विन्दति ग्रहरोगादिनाशं च कामितार्थफलप्रदम् इह जन्मनि सौख्यं च विष्णुसायुज्यमाप्नुयात्। नारायणो जगन्नाथो वारिजासनवन्दितः स्वामी पुष्करिणीवासी शङ्खचक्रगदाधरः पीताम्बरधरो देवो गरुडासनशोभितः कन्दर्पकोटिलावण्यकमलायतलोचनः इन्दिरापतिगोविन्दश्चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जय श्रीवेङ्कटेश्वरः। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः दारिद्र्यदुःखनिर्मुक्तो धनधान्यसमृद्धिमान् जनवश्यं राजवश्य सर्वकामार्थसिद्धिदं दिव्यतेजः समाप्नोति दीर्घमायुश्च विन्दति ग्रहरोगादिनाशं च कामितार्थफलप्रदम् इह जन्मनि सौख्यं च विष्णुसायुज्यमाप्नुयात्। नारायणो जगन्नाथो वारिजासनवन्दितः स्वामी पुष्करिणीवासी शङ्खचक्रगदाधरः पीताम्बरधरो देवो गरुडासनशोभितः कन्दर्पकोटिलावण्यकमलायतलोचनः इन्दिरापतिगोविन्दश्चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जय श्रीवेङ्कटेश्वरः। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः दारिद्र्यदुःखनिर्मुक्तो धनधान्यसमृद्धिमान् जनवश्यं राजवश्य सर्वकामार्थसिद्धिदं दिव्यतेजः समाप्नोति दीर्घमायुश्च विन्दति ग्रहरोगादिनाशं च कामितार्थफलप्रदम् इह जन्मनि सौख्यं च विष्णुसायुज्यमाप्नुयात्। नारायणो जगन्नाथो वारिजासनवन्दितः स्वामी पुष्करिणीवासी शङ्खचक्रगदाधरः पीताम्बरधरो देवो गरुडासनशोभितः कन्दर्पकोटिलावण्यकमलायतलोचनः इन्दिरापतिगोविन्दश्चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जय श्रीवेङ्कटेश्वरः। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः दारिद्र्यदुःखनिर्मुक्तो धनधान्यसमृद्धिमान् जनवश्यं राजवश्य सर्वकामार्थसिद्धिदं दिव्यतेजः समाप्नोति दीर्घमायुश्च विन्दति ग्रहरोगादिनाशं च कामितार्थफलप्रदम् इह जन्मनि सौख्यं च विष्णुसायुज्यमाप्नुयात्। नारायणो जगन्नाथो वारिजासनवन्दितः स्वामी पुष्करिणीवासी शङ्खचक्रगदाधरः पीताम्बरधरो देवो गरुडासनशोभितः कन्दर्पकोटिलावण्यकमलायतलोचनः इन्दिरापतिगोविन्दश्चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जय श्रीवेङ्कटेश्वरः। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः दारिद्र्यदुःखनिर्मुक्तो धनधान्यसमृद्धिमान् जनवश्यं राजवश्य सर्वकामार्थसिद्धिदं दिव्यतेजः समाप्नोति दीर्घमायुश्च विन्दति ग्रहरोगादिनाशं च कामितार्थफलप्रदम् इह जन्मनि सौख्यं च विष्णुसायुज्यमाप्नुयात्। नारायणो जगन्नाथो वारिजासनवन्दितः स्वामी पुष्करिणीवासी शङ्खचक्रगदाधरः पीताम्बरधरो देवो गरुडासनशोभितः कन्दर्पकोटिलावण्यकमलायतलोचनः इन्दिरापतिगोविन्दश्चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जय श्रीवेङ्कटेश्वरः। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः दारिद्र्यदुःखनिर्मुक्तो धनधान्यसमृद्धिमान् जनवश्यं राजवश्य सर्वकामार्थसिद्धिदं दिव्यतेजः समाप्नोति दीर्घमायुश्च विन्दति ग्रहरोगादिनाशं च कामितार्थफलप्रदम् इह जन्मनि सौख्यं च विष्णुसायुज्यमाप्नुयात्। नारायणो जगन्नाथो वारिजासनवन्दितः स्वामी पुष्करिणीवासी शङ्खचक्रगदाधरः पीताम्बरधरो देवो गरुडासनशोभितः कन्दर्पकोटिलावण्यकमलायतलोचनः इन्दिरापतिगोविन्दश्चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जय श्रीवेङ्कटेश्वरः। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः दारिद्र्यदुःखनिर्मुक्तो धनधान्यसमृद्धिमान् जनवश्यं राजवश्य सर्वकामार्थसिद्धिदं दिव्यतेजः समाप्नोति दीर्घमायुश्च विन्दति ग्रहरोगादिनाशं च कामितार्थफलप्रदम् इह जन्मनि सौख्यं च विष्णुसायुज्यमाप्नुयात्। नारायणो जगन्नाथो वारिजासनवन्दितः स्वामी पुष्करिणीवासी शङ्खचक्रगदाधरः पीताम्बरधरो देवो गरुडासनशोभितः कन्दर्पकोटिलावण्यकमलायतलोचनः। इन्दिरा। इन्दिरापतिगोविन्दश्चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जय श्रीवेङ्कटेश्वरः। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः दारिद्र्यदुःखनिर्मुक्तो धनधान्यसमृद्धिमान्। जनवश्यं राजवश्य सर्वकामार्थसिद्धिदं दिव्यतेजः समाप्नोति दीर्घमायुश्च विन्दति। ग्रहरोगादिनाशं च कामितार्थफलप्रदम् इह जन्मनि सौख्यं च विष्णुसायुज्यमाप्नुयात्। नारायणो जगन्नाथो वारिजासनवन्दितः स्वामी पुष्करिणीवासी शङ्खचक्रगदाधरः पीताम्बरधरो देवो गरुडासनशोभितः कन्दर्पकोटिलावण्यकमलायतलोचनः इन्दिरापतिगोविन्दश्चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जय श्रीवेङ्कटेश्वरः। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः दारिद्र्यदुःखनिर्मुक्तो धनधान्यसमृद्धिमान्। जनवश्यं राजवश्य सर्वकामार्थसिद्धिदं दिव्यतेजः समाप्नोति दीर्घमायुश्च विन्दति। ग्रहरोगादिनाशं च कामितार्थफलप्रदम् इह जन्मनि सौख्यं च विष्णुसायुज्यमाप्नुयात्। नारायणो जगन्नाथो वारिजासनवन्दितः स्वामी पुष्करिणीवासी शङ्खचक्रगदाधरः पीताम्बरधरो देवो गरुडासनशोभितः कन्दर्पकोटिलावण्यकमलायतलोचनः इन्दिरापतिगोविन्दश्चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जय श्रीवेङ्कटेश्वरः। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः दारिद्र्यदुःखनिर्मुक्तो धनधान्यसमृद्धिमान्। जनवश्यं राजवश्य सर्वकामार्थसिद्धिदं दिव्यतेजः समाप्नोति दीर्घमायुश्च विन्दति। ग्रहरोगादिनाशं च कामितार्थफलप्रदम् इह जन्मनि सौख्यं च विष्णुसायुज्यमाप्नुयात्। नारायणो जगन्नाथो वारिजासनवन्दितः स्वामी पुष्करिणीवासी शङ्खचक्रगदाधरः पीताम्बरधरो देवो गरुडासनशोभितः कन्दर्पकोटिलावण्यकमलायतलोचनः इन्दिरापतिगोविन्दश्चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जय श्रीवेङ्कटेश्वरः। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः दारिद्र्यदुःखनिर्मुक्तो धनधान्यसमृद्धिमान्। जनवश्यं राजवश्य सर्वकामार्थसिद्धिदं दिव्यतेजः समाप्नोति दीर्घमायुश्च विन्दति। ग्रहरोगादिनाशं च कामितार्थफलप्रदम् इह जन्मनि सौख्यं च विष्णुसायुज्यमाप्नुयात्। नारायणो जगन्नाथो वारिजासनवन्दितः स्वामी पुष्करिणीवासी शङ्खचक्रगदाधरः पीताम्बरधरो देवो गरुडासनशोभितः कन्दर्पकोटिलावण्यकमलायतलोचनः इन्दिरापतिगोविन्दश्चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जय श्रीवेङ्कटेश्वरः। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः दारिद्र्यदुःखनिर्मुक्तो धनधान्यसमृद्धिमान्। जनवश्यं राजवश्य सर्वकामार्थसिद्धिदं दिव्यतेजः समाप्नोति दीर्घमायुश्च विन्दति। ग्रहरोगादिनाशं च कामितार्थफलप्रदम् इह जन्मनि सौख्यं च विष्णुसायुज्यमाप्नुयात्। नारायणो जगन्नाथो वारिजासनवन्दितः स्वामी पुष्करिणीवासी शङ्खचक्रगदाधरः। पीताम्बरधरो देवो गरुडासनशोभितः कन्दर्पकोटिलावण्या कमलायतलोचनः इन्दिरापतिगोविन्दश्चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जय श्रीवेङ्कटेश्वरः। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः दारिद्र्यदुःखनिर्मुक्तो धनधान्यसमृद्धिमान् जनवश्यं राजवश्य सर्वकामार्थसिद्धिदं दिव्यतेजः समाप्नोति दीर्घमायुश्च विन्दति ग्रहरोगादिनाशं च कामितार्थफलप्रदम् इह जन्मनि सौख्यं च विष्णुसायुज्यमाप्नुयात्। नारायणो जगन्नाथो वारिजासनवन्दितः स्वामी पुष्करिणीवासी शङ्खचक्रगदाधरः पीताम्बरधरो देवो गरुडासनशोभितः कन्दर्पकोटिलावण्या कमलायतलोचनः इन्दिरापतिगोविन्दश्चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जय श्रीवेङ्कटेश्वरः। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः दारिद्र्यदुःखनिर्मुक्तो धनधान्यसमृद्धिमान् जनवश्यं राजवश्य सर्वकामार्थसिद्धिदं दिव्यतेजः समाप्नोति दीर्घमायुश्च विन्दति ग्रहरोगादिनाशं च कामितार्थफलप्रदम् इह जन्मनि सौख्यं च विष्णुसायुज्यमाप्नुयात्। नारायणो जगन्नाथो वारिजासनवन्दितः स्वामी पुष्करिणीवासी शङ्खचक्रगदाधरः पीताम्बरधरो देवो गरुडासनशोभितः कन्दर्पकोटिलावण्या कमलायतलोचनः इन्दिरापतिगोविन्दश्चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जय श्रीवेङ्कटेश्वरः। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः दारिद्र्यदुःखनिर्मुक्तो धनधान्यसमृद्धिमान् जनवश्यं राजवश्य सर्वकामार्थसिद्धिदं दिव्यतेजः समाप्नोति दीर्घमायुश्च विन्दति ग्रहरोगादिनाशं च कामितार्थफलप्रदम् इह जन्मनि सौख्यं च विष्णुसायुज्यमाप्नुयात्। नारायणो जगन्नाथो वारिजासनवन्दितः स्वामी पुष्करिणीवासी शङ्खचक्रगदाधरः पीताम्बरधरो देवो गरुडासनशोभितः कन्दर्पकोटिलावण्या कमलायतलोचनः इन्दिरापतिगोविन्दश्चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जय श्रीवेङ्कटेश्वरः। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः दारिद्र्यदुःखनिर्मुक्तो धनधान्यसमृद्धिमान् जनवश्यं राजवश्य सर्वकामार्थसिद्धिदं दिव्यतेजः समाप्नोति दीर्घमायुश्च विन्दति ग्रहरोगादिनाशं च कामितार्थफलप्रदम् इह जन्मनि सौख्यं च विष्णुसायुज्यमाप्नुयात्। नारायणो जगन्नाथो वारिजासनवन्दितः स्वामी पुष्करिणीवासी शङ्खचक्रगदाधरः पीताम्बरधरो देवो गरुडासनशोभितः कन्दर्पकोटिलावण्या कमलायतलोचनः इन्दिरापतिगोविन्दश्चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जय श्रीवेङ्कटेश्वरः। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः दारिद्र्यदुःखनिर्मुक्तो धनधान्यसमृद्धिमान् जनवश्यं राजवश्य सर्वकामार्थसिद्धिदं दिव्यतेजः समाप्नोति दीर्घमायुश्च विन्दति ग्रहरोगादिनाशं च कामितार्थफलप्रदम् इह जन्मनि सौख्यं च विष्णुसायुज्यमाप्नुयात्। नारायणो जगन्नाथो वारिजासनवन्दितः। स्वामी पुष्करिणीवासी शङ्खचक्रगदाधरः। पीताम्बरधरो देवो गरुडासनशोभितः। कन्दर्पकोटिलावण्या कमलायतलोचनः। इन्दिरापतिगोविन्दश्चन्द्रसूर्यप्रभाकरः। विश्वात्मा।